हीनाक्षरसमां नायमनिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च महर्षिभिरहर्निवं स्तौष्टव्यमानोक्तगुणैः। इदानीं वयं गतवर्गे ईषद्दुस्तुषु कृच्छ्राकृच्छ्रार्थेषु खल् इति सूत्रं दृष्टवन्तः। तत्र निमिमीलियां खल अचोरात्वं नेति वाच्यम् इति वार्तिकमपि अस्माभिः दृष्टं। तस्य वार्तिकस्य उदाहरणानि तत्र यत्र आत्वं न भवति इति विषयः आसीत्। तत्र मया उक्तं मीनादिमिनोति दीङां ल्यपि च इति सूत्रेण यद् आत्वं भवति तत्, तदनन्तरं पुनः विभाषालीयतेः इति सूत्रेण यद् वैकल्पिकम् आत्वं भवति तत् सुविलयः इत्यत्र ईषन्निमयः दुष्प्रमयः इत्यत्र मीनादिमिनोति दीङाम् इति यत् आत्वमस्ति तत्, सुविलयः इत्यत्र विभाषालीयतेः इति सूत्रेण यद् वैकल्पिकम् आत्वं तस्य निषेधः च कृतः अस्ति अत्र। तदनन्तरं पुनः निमयः इत्यत्र मिनादिमिनोति दीङां ल्यपि च इति आत्वं तस्य निषेधः, मयः इति तदुदाहरणम् आत्वनिषेधः। तत्र मी धातोः तत्र अच् प्रत्ययः, तदनन्तरं तत्र आत्वनिषेधः, लयः इत्यत्रापि आत्वनिषेधः इति एवं तत्र उदाहरणानि दत्तानि सन्ति। तत्र सर्वत्र तत्र सूत्रद्वयम् अस्माभिः स्मर्तव्यं। विभाषालीयतेः इति एकं सूत्रं, मीनातिमिनोति दीङां ल्यपि च इति अपरं सूत्रम्। एताभ्यां सूत्राभ्यां तत्र आत्वं विधीयते धातोः, तस्य निषेधः अनेन वार्तिकेन क्रियते। निमिमीलियां खलचोरात्वं न इति वाच्यम् इति वार्तिकेन इति सः विषयः तत्र समाप्तः। तदनन्तरं पुनः अग्रिमसूत्रं प्रति वयम् इदानीं गच्छामः। तावत्पर्यन्तमेव तस्य विवरणं कर्तव्यमस्ति। अग्रिमं सूत्रं तत्र अस्ति उपसर्गात् खल् खञोः इति अग्रिमं सूत्रम्। उपसर्गात् खल् खञोः इति सूत्रमस्ति। उपसर्गादेव लभेः नुं स्यात् इति तत्र आनुषङ्गिकं सूत्रं। सप्तमाध्यायस्य प्रथमपादस्य सप्तषष्टितमं सूत्रमस्ति। उपसर्गात् खल् खञोः इति सूत्रम्। तत्र एवमस्ति, एतत् सूत्रं वयम् अष्टाध्याय्यां पश्यामः। तत्र भवन्तः पश्यन्तु, उपसर्गात् खल् खञोः इति सूत्रमस्ति। तत्र एवमस्ति, खल् च खञ् च तयोः इतरेतरयोगद्वन्द्वः। खल् च खञ् च तयोः इतरेतरयोगद्वन्द्वः तत्र खल् खञौ इति तत्र अस्ति। तयोः इति खल् खञोः इति अस्ति। तद् सप्तमी द्विवचनम्, उपसर्गात् इति पञ्चमी एकवचनम्। लभेः इति अनुवर्तते, लघु धातोः इत्यर्थः। लभेश्च इति सूत्रात् लभेः इति अनुवर्तते, नुम् इति अनुवर्तते, इति तो नुम् धातोः इति सूत्रात् अङ्गाधिकारः। उपसर्गात् लभेः खल् खञोः नुम् स्यात् इति उक्तम्। अत्र
सम्पूर्णसूत्रस्य अर्थः एवं भवति। तत्र एवमस्ति उपसर्गात् परस्य, तत्र वस्तुतः नियमयति उपसर्गात् परस्य एव लघुधातोः खल् इति अस्ति। तत्र एवमस्ति किमस्ति खल् अनन्तरं खञ्प्रत्यये परे उपसर्गसहित लघुधातोः किं भवति नुमागमः भवति, अन्यथा नास्ति इति अस्ति। तत्र लघुधातोः विषयः अत्र अस्ति। किमर्थम् इत्युक्ते लभेश्च इति सूत्रेणैव वस्तुतः अत्र नुमागमः भवति। लभेश्च इति सूत्रमस्ति। तथापि पुनः द्वितीयं सूत्रं पुनः उपसर्गात् खल्खञ्योः इति सूत्रेण पुनरपि विधानं लघुधातोः इत्यनेनैव अजातिप्रत्यये परे नुमागमः पूर्वमेव उक्तमस्ति। इत्युक्ते उपसर्गात् परस्य लघुधातोः खल् प्रत्यये परे किं भवति, खञ् प्रत्यये परे अपि नुमागमः पूर्वमेव सिद्धः, यतः द्वावपि यतो अजातिप्रत्ययौ। तर्हि तथापि अनेन सूत्रेण पुनः नुमागमः उच्यते पूर्वेणैव सिद्धे। अत्र इदं पुनर्विधानं नियमार्थं किं नियमयति, लघुधातोः खल् प्रत्यये परे खञ् प्रत्यये परे नुमागमः भवति चेत् उपसर्गस्य स्थितौ एव भवति, केवलस्य लघुधातोः न भवति इत्याशयः। एतदेव तस्य अत्र नियमयति। लघुधातोः खल् प्रत्यये परे खञ् प्रत्यये परे नुमागमः भवति चेत् उपसर्गस्य उपस्थितौ एव भवति, केवलस्य लघुधातोः न भवति इति तत्र नियमयति अनेन सूत्रेण। तदेव तत्र एषः नियमभागः एतस्य, तदस्माभिः द्रष्टव्यमस्ति। नियमभागः अस्ति उपसर्गसहित लघुधातोः एव खल् प्रत्यये परे खञ् प्रत्यये परे नुमागमः भवति, अन्यथा न भवति इत्यर्थः। तदेव तत्र किम् उपसर्गादेव इति तत्र उक्तमस्ति। तत्र पश्यतु खल् प्रत्यये परे तत्र उदाहरणाय अस्ति ईषत् प्रलम्भः इति अस्ति। ईषत् प्रलम्भः, ईषत् प्रलभ इति अ इति भवति, तदुदाहरणं तस्य। तत्र नुमागमः भवति ईषत् प्रलम्भः इति तत्र भवति। एवमेव दुष्प्रलम्भः, ईषत् दुष्षु कृच्छ्राकृच्छ्रेषु खल् इति अस्ति, उपपदमस्ति। तत्र ईषत् प्रालभ एतत् प्रक्रिया अपि अत्र दत्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। तत्र खल् प्रत्ययः ईषत् प्रालभ आ इति भवति। ईषत् उपसर्गात् खल् खञ्योः इति खल् प्रत्यये परे नुमागमः मिदजो अन्त्यात् परः इत्यनेन। एवम् ईषत् प्रा अनन्तरं तत्र नुमागमः भवति, नुमागमः मध्ये आगच्छति, तर्हि प्र ल न भ आ इति भवति, नुमागमः मध्ये भवति। ईषत् प्रलम्भ इति नश्चपदान्तस्य झलि इति तत्र अनुस्वारः। तदनन्तरम् अनुस्वारस्य तत्र पुनः खरिच इति सूत्रेण दकारस्य चर्त्वे तकारः ईषत्, एतत् सर्वं भवति ईषत् प्रलम्भ अनुस्वारस्य इ परसवर्णः। अत्र पुनः प्रक्रिया लेखनीया नास्ति, भवन्तः इतः द्रष्टुं शक्नुवन्ति, एषा प्रक्रिया अस्ति। तदनन्तरं पुनः वयम् अग्रे गच्छामः। अनुपसर्गस्य अत्र प्र इति उपसर्गसहितम् उक्तम्, ईषत् प्रलम्भः इति उक्तम्। ईषत् प्रलम्भः इति उपसर्गसहितस्य उदाहरणं दत्तम्। उपसर्गरहितस्य पश्यतु, ईषत् लभ खल्, तत्र ईशल्लभ इत्येव भवति, तत्र नुमागमः न भवति, कारणं तत्र उपसर्गः नास्ति। अत्र पूर्व उदाहरणे प्र इति उपसर्गः अस्ति, द्वितीय उदाहरणे उपसर्गः नास्ति। तेन कारणेन तत्र किं न भवति, तत्रापि तत्र नुमागमः न भवति इत्यर्थः, नुमागमः न भवति इति उदाहरणद्वयं। तत्र एकम् उदाहरणम् अपरं तु प्रत्युदाहरणं,
इति द्वयं तत्र दत्तमस्ति। इदानीं प्रक्रिया पुनः विशेषतया अहं न लिखामि, अत्र इतः एव भवन्तः प्रक्रियाम् अवगन्तुं शक्नुवन्ति। तर्हि एवं सः विषयः अस्ति। अर्थात् लघुधातोः खल् प्रत्यये खञ् प्रत्यये परे किं भवति, यदा उपसर्गसहित लघुधातोः नुमागमः भवति अन्यस्य न भवति इति उदाहरणम् अत्र सिद्धान्तकौमुद्याम् अन्यानि अपि उदाहरणानि दत्तानि सन्ति। पश्यतु, ईषत् प्रलम्भः, दुष्प्रलम्भः, सुप्रलम्भः, उपालम्भः इत्यादि उदाहरणानि दत्तानि सन्ति। एतत् सर्वं समानमेव, सर्वत्र समाना प्रक्रिया। ईषद् इत्यस्य स्थाने दुस् इति भवति चेत् दुष्प्रलम्भः इति भवति, सु इति भवति चेत् सुप्रलम्भः इति भवति, उप इति भवति चेत् उपालम्भः इति भवति। उपसर्गात् किम् इति तस्यापि प्रत्युदाहरणमपि वयं दृष्टवन्तः। ईषल्लभः इति तत्र दत्तम्, अत्र लाभः इति दत्तमस्ति। लाभः इति ईषल्लभः वा लाभः, लाभः इत्यत्रापि एवमेव भवति, तत्र नुमागमः न भवति। लघुधातोः खल् प्रत्ययः अनन्तरं खञ् प्रत्ययः भवति चेत् एवं नुमा एवम् अस्ति। तर्हि एतावदेव तस्य विवरणमस्ति। उपसर्गात् खल् खयोः इति सूत्रं, तस्य सूत्रस्य विवरणम् एवमस्ति। नियमसूत्रमस्ति, नियमयति। अत्र उपसर्गसहित लघुधातोः एव नुमागमः भवति खल् प्रत्यये खञ् प्रत्यये भवति, अन्येषां न भवति इति उक्तम्। इतोपि वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति, समानः विषयः किञ्चित्, न सुदुर्भ्यां केवलाभ्याम् इति उक्तम्। तत्रापि पुनः एकः प्रतिप्रसवः इव अस्ति। यत्र लघुधातुः सु अथवा दुर् उपसर्गेण सह भवति, सु दुर् भिन्नम् उपसर्गं विना यत्र प्रयुज्यते तत्र खल् प्रत्यये खञ् प्रत्यये च परे किं न भवति, लभेः नुम् स्यात्, नुम् न स्यात् खल् खञोः इति भवति। अर्थात् सु उपसर्गसहित लघुधातोः खल् प्रत्यये परे खञ् प्रत्यये परे किं भवति, नुमागमः भवति इति उक्तम्। इदानीं किं भवति, उपसर्गान्तररहिताभ्यां सुदुर्भ्याम् इति अस्ति। खल् अनन्तरं खञ् प्रत्यये परे सु अनन्तरं दुर् उपसर्गेण युक्तः भवति, अन्य उपसर्गरहित लघुधातोः नुम् न भवति इति अस्ति। इत्युक्ते किमस्ति, केवलं सु अनन्तरं दुर् एतौ द्वौ प्रत्ययौ परतः एतौ सौ उपसर्गौ भवतः, तर्हि तत्र केवलं सु केवलं दुर् इति उपसर्गद्वयं भवति, तत्र किं न भवति, तत्र नुमागमः न भवति। तेन सह अन्य उपसर्गः अपि अस्ति चेत् भवति। तेन कारणेनैव तत्र भवन्तः जानन्ति सुलभम् इति उदाहरणमस्ति। पश्यतु, सुलम्भम् इति नास्ति, तत्र उपसर्गः अस्ति, उपसर्गः तु तत्र अस्ति एव सु इति, परन्तु नुमागमः न भवति। किमर्थं, तत्र केवलं सु अस्ति। एवमेवं दुर्लभं प्रसिद्धम् एतत् सर्वं प्रसिद्धशब्दाः, सुलभं दुर्लभम् इत्यादि प्रसिद्धशब्दाः। तत्र उभयत्रापि सुलभम् इत्यत्रापि नुमागमः नास्ति, दुर्लभम् इत्यत्रापि नुमागमः नास्ति। कारणं केवलं सु इति उपसर्गः लघुधातोः भवति, केवलं दुर् इति उपसर्गः यदि लघुधातोः भवति तर्हि तत्र खल् प्रत्यये परे खञ् प्रत्यये परे नुमागमः न भवति इति तत्र कश्चन अपरः विशेषनियमः। तदेव उक्तं, यत्र लघुधातुः सु अथवा दुर् इत्येतेन उपसर्गेण सह अन्यम् उपसर्गं विना यत्र प्रयुज्यते
तत्र खल् प्रत्यये परे खञ् प्रत्यये च परे तस्य नुमागमः न भवति इति तस्य विवरणम् अस्ति। तत्र नुमागमः न भवति, तत्र नुमागमः न भवति इति पश्यतु। तत्र उदाहरणाय पश्यतु। अत्र डुलभश् इति लभ धातु, तत्र सु इति उपसर्गः, सु इति उपसर्गः, लभ धातु, ईषदुस्सुषु कृच्छ्राकृच्छ्रार्थेषु खल् इति खल् प्रत्ययः, तर्हि सु लभ अ इति भवति। अत्र पश्यतु, उपसर्गात् खल् खञोः इति खल् प्रत्यये परे नुमागमे प्राप्ते न सुदुर्भ्यां केवलाभ्याम् इत्यनेन केवलं सु उपसर्गः अस्ति चेत् सः निषिध्यते। अत्र नुमागमः न भवति, सुलभ इति भवति, सुलभ इति भवति, दुर्लभ एवं दुर्लभ इत्यपि भवति। यदि सु उपसर्गेण सह अन्यः उपसर्गः अस्ति चेत् खल् प्रत्यये परे नुमागमः अवश्यं भवति। यदा सु इति उपसर्गः, तदनन्तरं प्र इति उपसर्गः, तदनन्तरं लभ धातु, तदनन्तरं खल् प्रत्ययः, तर्हि नुमागमः भवति। सुप्रलम्भ इति उदाहरणं भवति, सुप्रलम्भ इति उदाहरणं भवति। तत्र तु नुमागमः भवति। तर्हि विषयः स्पष्टः। कथं? तत्र एवमस्ति, यदि लभधातोः पूर्वं केवलं सु केवलं दुर् इति उपसर्गद्वयं भवति, तर्हि तत्र खल् प्रत्यये खञ् प्रत्यये परे नुमागमः न भवति। तेन सह अन्यः कश्चन प्रत्ययः भवति, उपसर्गः भवति, तत्र तु भवति। तदेव उदाहरणद्वयम्, उदाहरणं प्रत्युदाहरणम्, एतद्द्वयमपि तत्र दर्शितम्। उदाहरणं तु तत्र सुलभम् इति अस्ति, दुर्लभम् इति अस्ति, उभयत्रापि नुमागमः नास्ति। प्र इति उपसर्गः अपि तेन सह भवति, तर्हि तत्र नुमागमः भवति। तस्य प्रत्युदाहरणं सुप्रलम्भ इति भवति, सुप्रलम्भम् इति भवति, तदत्र दृश्यते। परमत्र पश्यतु, सु अनन्तरं प्र अनन्तरं लभ, तत्र उपसर्गद्वयं सुप्रलम्भ इति भवति। एवं तत्र उदाहरणानि दत्तानि सन्ति। एतद् भवन्तः द्रष्टुं शक्नुवन्ति। एतदपि अत्र अस्ति इति कृत्वा पुनः विशेषतया तत्र वक्तव्यं नास्ति इत्यर्थः। इदानीं तत्र कश्चन प्रश्नः अस्ति, तदेव तत्र शास्त्रसंवादः इति तत्र उच्यते। एतदपि भवन्तः द्रष्टुं शक्नुवन्ति। अत्र एकः प्रश्नोत्तररूपेण यद्दत्तमस्ति। सु उपसर्गः अन्येन उपसर्गेण सह आगच्छति तर्हि खञ् प्रत्यये परे लभधातोः नुमागमः अवश्यं भवेत् किल। अर्थात् सुप्रत्ययः तेन सह अपरः कश्चन प्रत्ययः उपसर्गः अपि भवति, तर्हि तत्र निश्चयेन किं भवितुमर्हति, नुमागमः भवितुमर्हति। तर्हि आम् इति आचार्यः, सत्यं। छात्रः तस्य प्रश्नः, तर्हि अतिसुलभः अतिदुर्लभः एतौ शब्दौ अशुद्धौ एव भवेताम्। किमर्थं? तत्र सु अस्ति, तेन सह अपरः कश्चन उपसर्गः अपि अस्ति। तत्र सु इति उपसर्गः अस्ति, तेन सह अति इति उपसर्गः अपि अस्ति। तर्हि अतिसुलभः इति अस्ति, तः दुष्टः प्रयोगः खलु। कारण तत्र उपसर्गद्वयम् अस्ति चेत् नुमागमेन भाव्यं तत्र नुमागमः भवेदेव, परन्तु अत्र नुमागमः नास्ति। अतिसुलभः अतिदुर्लभः इत्यादि उदाहरणेषु नुमागमः नास्ति। तर्हि कथं योग्यमेतत्? कारणं तदेव पश्यतु, अतिसुलभ तत्र तस्य उत्तरं कथयति। तत्र किमस्ति, अति इत्यस्य उपसर्गसंज्ञा नास्ति। अत्र अस्मिन् उदाहरणे अतिसुलभम् अतिदुर्लभम् इत्यत्र किमस्ति,
अति इत्यस्य किं नास्ति, उपसर्गसंज्ञा नास्ति, तस्य कर्मप्रवचनीयसंज्ञा अस्ति। कर्मप्रवचनीयसंज्ञा भवति चेत् तत्र उपसर्गसंज्ञा न भवति, गतिसंज्ञापि न भवति इति वयं जानीमः। तस्मादेव अत्र अति पश्यतु, अतिसुलभ इत्यत्र वस्तुतः शब्दद्वयं ज्ञेयम्, अति इति सुलभ इति। अत्र आदौ सुलभ इति शब्दः सिद्ध्यति, तत्र च न सुदुर्भ्यां केवलाभ्याम् इति नुमागमः अवश्यमेव निषिध्यते। करेक्ट, सुलभः इत्यत्र नुमागमः निषिध्यते। ततः अतिरतिक्रमणे च इति अनेन अतिक्रमणार्थे अति इति कर्मप्रवचनीयः शब्दः प्रयुज्यते। सुलभात् अधिकं तत् अतिसुलभम् अनेन प्रकारेण अत्र अस्य सिद्धिः दीयते। एवमेव अतिदुर्लभ इत्यपि ज्ञेयम् इति। तर्हि एवमस्ति, परन्तु यदि केनचित् अति इति उपसर्गेण सह सु इति उपसर्गं प्रयुज्य रूपम् इष्यते चेत् इति प्रश्नः, स्पष्टः प्रश्नः। यदि कोऽपि अति इति कर्मप्रवचनीयमिति न इच्छति, कश्चन अति इति उपसर्गेण सह सु इति प्रयुज्य रूपम् इष्यते चेत् तस्यां स्थितौ उपसर्गयोः उपस्थितौ उपसर्गात् खल् खञ्योः इति नुमागमः अवश्यमेव स्यात्। तर्हि येन अतिसुलम्भ अतिदुर्लम्भ इत्यादि प्रयोगाः भवन्ति एव, एतौ शब्दौ सिद्ध्येताम्। अतिसुलम्भः अतिदुर्लम्भः इति रूपं तु भवति, इति रूपे भवतः। किमर्थं, यदि कोऽपि मनसि इच्छति किं तत्र अति इति उपसर्गः एव अस्तु, कर्मप्रवचनीयः मास्तु, तर्हि भवति अतिसुलम्भ इति भवति, अनन्तरम् अतिदुर्लम्भ इत्यपि भवति। परन्तु तथा प्रयोगः विरलः, तथा प्रयोगः बहुशः न दृश्यते। प्रसिद्धप्रयोगाः अतिसुलभ अतिदुर्लभ इत्येव अस्ति, तत् एतस्य वैशिष्ट्यं। तर्हि एवं तस्य एतदेव सिद्धान्तकौमुद्यां वयं पश्यामः। पश्यतु, अत्र उपसर्गान्तररहिताभ्यां सुदुर्भ्यां लभेः नुं न स्यात् खल् ख्वन्योः सुलभम् इति उक्तं, दुर्लभम् इति उक्तं। केवलाभ्यां किं सुप्रलम्भः इति प्रत्युदाहरणम्, अतिदुर्लम्भः इति प्रत्युदाहरणं। कथं तर्हि अतिसुलभम् अतिदुर्लभम् इति एतस्यैव विवरणं वयं तत्र कृतवन्तः। तत्र किम् उक्तं, यदा यदा तत्र स्वति सु अनन्तरम् अति कर्मप्रवचनीयौ तथा भविष्यति इति उक्तं। तत्र सुलभम् अतिसुलभम्, तत्र सु अतिसुलभम् इत्यत्र यदा स्वती कर्मप्रवचनीयौ इति उक्तं, तत्र स्वती कर्मप्रवचनीयौ सु इति, अनन्तरं तत्र अतिसुलभम् इत्यत्र सुः पूजायाम्, अनन्तरम् अतिरतिक्रमणे च, एतयोः द्वयोरपि कर्मप्रवचनीयसंज्ञा अस्ति। तस्मादेव अतिसुलभम् इत्यत्र उपसर्गः एव नास्ति। अति इति अतिरतिक्रमणे इति, सु इत्यस्यापि कर्मप्रवचनीयसंज्ञा भवितुमर्हति सुपूजायाम्। एवं तत्र कर्मप्रवचनीयसंज्ञा भवति, उपसर्गसंज्ञा नास्ति। तस्मात् तत्र नुमागमस्य विषयः नास्ति, तत्र नुमागमः तु न भवति इति उक्तं। तदेव अतिसुलभं तत्र अतिदुर्लभम् उभयत्रापि एको उपसर्गः केवलं, सु इति केवलम् एकः उपसर्गः, दुर् इति केवलम् एकः उपसर्गः इत्येव अस्माभिः गणनीयमस्ति इति आचार्यस्य तत्र कथनमस्ति। एतावदेव तस्य सूत्रस्य विवरणमस्ति। अयं विषयः अत्र समाप्तः। तर्हि सुलभम् अतिसुलभम्
अतिसुलभम इत्यादि प्रयोगाः संदर्भानुसारं भवन्ति इत्यर्थः। यदा विवक्षा वक्तुः इच्छा विवक्षा विवक्षानुसारं तत्र प्रयोगाः भवन्ति इति तत्र यदि भवन्तः अति इत्यस्य उपसर्गत्वम् इष्यते भवद्भिः तर्हि तत्र तु नुमागमः भवति। यत्र उपसर्गत्वं न इष्यते कर्मप्रवचनीयत्वम् इष्यते तत्र तु नुमागमः न भवति इति अतिसुलभ इत्यपि रूपमस्ति अतिसुलम्भ इत्यपि रूपमस्ति। एतावदेव तस्य विवरणमस्ति। अग्रे गच्छामः। प्रकरणमनुसरामः। इदानीं तृतीय अध्यायस्य तृतीयपादस्य 27+100तमं सूत्रं कर्तृकर्मणोश्च भूकृञोः इति सूत्रम्। कर्तृकर्मणोश्च भूकृञोः इति सूत्रम्। तत्र कर्ता च कर्म च इति कर्तृकर्मणि तयोः कर्तृकर्मणोः इति अस्ति। कर्ता च कर्म च कर्तृकर्मणि तयोः कर्तृकर्मणोः इति तस्य विग्रहवाक्यम्। तदनन्तरं पुनः द्वितीयमस्ति भूकृञोः इति। भूश्च कृञ् च भूश्च कृञ् च भूकृञौ तयोः इति भूकृञोः इति भवति। इति तत्र कर्तृकर्मणोः च भूकृञोः इति त्रिपदं सूत्रम्। त्रिपदं सूत्रमस्ति। पश्यतु। कर्तृकर्मणोः इति सप्तमी द्विवचनं, च इति अव्ययं, भूकृञोः इति षष्ठी द्विवचनम् एवमस्ति। ईष्टदुःसुषु इति अनुवर्तते। पूर्वसूत्रम् ईष्टदुःसुषु खल् अनुवर्तते, तस्मादेव रचनाकृत्सेषु अनुवर्तते इत्युक्ते पूर्णसूत्रम् अनुवर्तते इत्यर्थः। तदतिङ् इति कर्तृकर्मणोश्च भूकृञोः इति अस्ति। भूधातुः करोतेः कृधातोः च यथासंख्यं कर्तरि कर्मणि च उपपते चकारादि यदा काशिकायाम् एतस्य विवरणं किञ्चित् भिन्नम् अस्ति। यथासंख्यनियमः अत्र कृतः अस्ति, परन्तु सिद्धान्तकौमुदीकारः यथासंख्यमिति न पश्यति। तदेव यथासंख्यं न इष्यते इति अस्ति। तस्मात् वयं सिद्धान्तकौमुदी फॉलो कुर्मः। तत्र कारणम् अत्र तु यथासंख्यमिति अहं न जानामि, तथा दृश्यते अत्र यथासंख्यमिति। वस्तुतः यथासंख्यं नास्ति, यथासंख्यं न इष्यते इति। पश्यतु। कर्तृकर्मणोः ईषदादिषु उपपदेषु भूकृञोः कल् स्यात्, यथासंख्यं न इष्यते इति अस्ति। कर्ता कर्म उपपदे, ईषद दुससु उपपदे च भूधातोः कृधातोः खल् प्रत्ययः भवति इति अस्ति। कर्ता अनन्तरं कर्म तथा एकम् उपपदं। कर्ता वा भवतु कर्म वा भवतु, कर्ता वा भवतु कर्म वा भवतु। तस्मात् अत्र कर्तृकर्मणोः भूकृञोः इति यथासंख्यं नास्ति। कर्तरि उपपदे भूधातोः, कर्मणि उपपदे कृञ् धातोः इति यथासंख्यमस्ति खलु, तदत्र नास्ति। कर्तृकर्मणोः भूधातोः कर्तरि कर्मणि, कृञ् धातोः अपि कर्तरि कर्मणि, अर्थात् यथासंख्यनियमः अत्र नास्ति। कीदृशनियमः? यदा यदा तत्र कर्ता तस्मात् किं भवति? भू उपपदे भू धातोः, कर्मणि उपपदे कृ धातोः इति यथासंख्यनियमः अत्र न स्वीकर्तव्यः।
यदा वयं एचोयवायावः इत्यत्र वयं पश्यामः खलु ए इत्यस्य स्थाने ए इत्यस्य तथा नास्ति अत्र उभयत्रापि भवति अर्थात् कर्तरि उपपदे कर्मणि उपपदे भूतातोः खल् कर्मणि उपपदे कर्तरि उपपदे कृञ् धातोः अपि खल् भवति इति तत्र उभयत्रापि भवति यथासंख्यनियमः अत्र न प्रवर्तते यथासंख्यं न इष्यते इति कर्तृकर्मणि च धातोः अव्यवधानेन प्रयुज्ये तत्र साक्षादेव भवति कर्तृकर्मणि च धातोः व्यवधानेन विना यदा प्रयुज्ये इति अस्ति प्रयुज्ये इति ईशादयतस्तु ततः प्राक् इति अस्ति अर्थात् सुबन्धकर्ता अथवा कर्म धातोः अव्यवधानेन उपस्थितः भवेत् ईषदादि धातोः पूर्वं भवतु इति अस्ति तत्र एवं नियमः अस्ति तत्र कर्तृकर्मणि च धातोः अव्यवधानेन प्रयुज्ये ईषदादयः तु ततः प्राक् इति अस्ति पश्यामः तत्र उदाहरणेन तत् स्पष्टं भवति तत्र अस्ति अनन्तरं वार्तिकमपि अस्ति कर्तृकर्मणोः च्व्यर्थयोरिति वाच्यम् इति एकं वार्तिकम् कर्तृकर्मणोः च्व्यर्थयोः इति वाच्यम् च्वि इति प्रत्ययः अस्ति च्वि इति प्रत्ययः अस्ति च्वि प्रत्ययस्य अर्थः यत्र भवति तत्रैव अयं प्रयोगः भवति च्वि इत्यस्य कः अर्थः अभूत तद्भावे च्वि इति अस्ति च्वि प्रत्ययस्य प्रयोगः अभूत तद्भावः इत्यत्र तत्र भवति अभूत तद्भावः यत्र भवति कृभ्वस्ति योगे संपद्य कर्तरि च्वि इति सूत्रमस्ति कृभ्वस्ति योगे संपद्य कर्तरि च्वि इति तत्र नियमः इत्युक्ते अभूत तद्भावः यत्र भवति पूर्वं तथा नासीत् अनन्तरं तथा कृतम् अशुक्लं शुक्लं करोति इति शुक्लीकरोति अशुद्धं शुद्धं करोति इति शुद्धीकरोति इत्यादि प्रयोगाः भवन्ति तच्चि प्रत्ययान्तः शुद्धः अभूत तद्भावः इत्युच्यते तदेव च्व्यर्थः इत्युक्ते च्व्यर्थः इत्यस्य आशयः एवमस्ति तत्र च्वि प्रत्ययस्य अर्थः यत्र भवति तादृशः इत्युक्ते अभूत तद्भावार्थः यत्र भवति तत् तत्र च्वि प्रत्ययः भवितव्यः इति आवश्यकता नास्ति च्वि प्रत्ययस्य अर्थः भवेत् तत्र च्वि प्रत्ययेन भाव्यम् इति नियमः नास्ति च्वि प्रत्ययस्य अर्थः भवति तस्मात् तत्र कर्तृकर्मणोः च्व्यर्थयोरिति वाच्यम् इति उक्तम् उदाहरणेन वयं पश्यामः उदाहरणमस्ति खित्वान् तत्र उदाहरणपूर्वम् एतदस्ति खित्वात् मुम् इत्यपि उक्तं तत्र खित्वमस्ति अर्थात् खल् अस्ति खलु खल् प्रत्ययः खित् अस्ति इति कृत्वा तत्र अरुद्विषदजन्तस्य मुम् इति एकं सूत्रं तेन मुम् आगमः भवति अरुद्विषदजन्तस्य मुम् इति सूत्रं वयं पठितवन्तः पूर्वम् इदं सूत्रं तत्र मुम् आगमः भवति अरुद्विषदजन्तस्य खिदन्ते उपपदे अरुस् द्विषदित्येतयोः अनन्ता एवमस्ति उत्तरपदे मुमागमः भवति अनव्ययस्य इति अस्ति अरुषः द्विषतः अचन्तस्य च मुमागमः स्यात् खिदन्ते उत्तरपदे न तु अव्ययस्य इति अस्ति एवं नियमः अस्ति तत्र खित्वात् मुमागमः भवति केन सूत्रेण अरुद्विषद् अजन्तस्य मुम् इति सूत्रेण तत्र मुमागमः भवति तदेव अत्र दर्शितं किं एतत् मुम् इति खित्वात् मुम् इति अत्र अस्माभिः किं सूत्रं स्मर्तव्यम् अरुद्विषद् अजन्तस्य मुम् इति सूत्रम् अस्माभिः द्रष्टव्यम् खित्वात् मुम् इति अस्ति तर्हि तदस्ति तदनन्तरं पुनः तत्र पश्यतु खित्वात् मुम् इति अस्ति
इदानीं एतावदुक्त्वा उदाहरणं पश्यतु। अनाढ्येन दुःखेन भूयते इति दुराढ्यं भवम् इति शब्दः। यदा कश्चन अनाढ्यरूप दुःखे भवति इति, आढ्यः नास्ति, धनिकः नास्ति, अनाढ्यता, अनाढ्यस्य आढ्यता इति कठिनतया भवति। तस्मादेव अनाढ्यरूप दुःखं यः अनुभवति तदेव अनाढ्येन दुःखेन भूयते इति शब्दः, इति अर्थः। दुराढ्यं भवम् इति अस्ति। भूधातोः उदाहरणमस्ति। ईषदाढ्यं भवम् इति तत्र अपरम् उदाहरणमपि अस्ति। स्वाढ्यं भवम् इत्यपि अस्ति। एवमेव कृधातोः ईषदाढ्यङ्करः, दुराढ्यङ्करः, स्वाढ्यङ्करः इत्यपि अस्ति। अत्र च्वि अर्थः अस्ति। तत्र कथं भवति, यदा प्रक्रिया मध्ये एवं भवति, तत्र दुर् इति अस्ति, एवं भवति, दुर् इति अस्ति। तदनन्तरम् आढ्य इति अस्ति। आढ्य इति शब्दः एवं आढ्य, दुर्, आढ्य, आढ्येन भाव्यम् इति टा प्रत्ययः अस्ति, तस्य लोपः भवत्येव, तदहम् अत्र न करिष्यामि। भूधातु दुर् आढ्येन इति अस्ति खलु, आढ्येन इति अस्ति इति आढ्य टा भवति। अस्तु नाम तदनन्तरम् अनेन सूत्रेण कर्तृकर्मणोश्च भूकृञोः इति सूत्रेण अत्र खल् प्रत्ययः भवति। खल् प्रत्ययः भवति। खल् प्रत्ययः भवति। खल् प्रत्ययः भवति चेत् तस्य आशयः अ इति अवशिष्यते। तर्हि दुर् आढ्य भू आ इति भवति। धुर् आढ्य भू आ, भू आ इति भवति। तत्र किं भवति, खल् प्रत्ययः परे अस्ति, भूधातोः गुणः भवति। भूधातोः गुणः भवति चेत् किं भवति, भो इति भवति। भो अनन्तरम् आ इति भवति। भो आ भवति चेत् तत्र किं भवति, अवादेशे भाव इति भवति। एवं भवति, भव इति भवति। तर्हि तत्र दुराढ्य इति तत्र भवति। दुराढ्य इति भवति, तदनन्तरं भव इति भवति। एतत् पश्यतु, एवं एवं भवति, दुराढ्य भव। अत्र दुराढ्य भव इति स्थिते तत्र अरुर्द्विषदजन्तस्य मुम् इति मुमागमः भवति। तर्हि दुराढ्य म भव इति भवति। दुराढ्य म भव इति भवति। दुराढ्य म भव इति स्थिते तस्य पुनः तत्र एवं भवति। एतत् मिलित्वा दुराढ्यं भव एवं भवति। दुराढ्यं भव इति भवति। एवं दुराढ्यं भव इत्यस्मात् सुप्रत्ययः भवति। सुप्रत्ययस्य अमादेशः भवति। अमादेशस्य पूर्वरूपे दुराढ्यं भवम् इति तत्र शब्दः निष्पद्यते। एवं एतस्य शब्दस्य निष्पत्तिः भवति। एवमेव अन्ये शब्दाः द्रष्टव्याः। एवमेवं यदा यदा दुर् इत्यस्य स्थाने सु इति भवति चेत् स्वाढ्यं भवम् इति भवति। दुर् इत्यस्य स्थाने ईषत् इति भवति चेत् ईषदाढ्यं भवम् इति भवति। एवम् उदाहरणानि द्रष्टव्यानि। एवमेवं भूधातोः स्थाने कृ धातु भवति इति चिन्तयतु। कृ इति भवति। कृ भवति चेत् कर्, कर् भवति। गुणः भवति चेत् कर् इति भवति। कर्
मुमागमः भवति, मुमागमः भवत्येव। तर्हि दुराढ्य कर मुमागमः भवति एवं दुराढ्यं। तत्र किं भवति, मकारस्य स्थाने ङकारः भवति इति भेदः अस्ति। दुराढ्यङ्करः इत्यत्र तत्र एतद् भवन्तः जानन्ति, तत्र ङकारः भवति, ङकारः भवति चेत् तत्र एवं भवति, एतत् ङकारस्य ङकारः भवति एवं दुराढ्यङ्करः इति उदाहरणम्। तस्य व्युत्पत्ति एवं तस्य प्रक्रिया भवति। दुराढ्यङ्करः, ईषदाढ्यङ्करः, स्वाढ्यङ्करः इति तत्र उदाहरणत्रयम्। एतावदेव तत्र विवरणमस्ति। पश्यतु, दुःखेन भूयते इति ईषदाढ्यं भावम्, ईषदाढ्यं भावम् इति एकमस्ति। किञ्चित् इत्यर्थे सु आढ्यं भावम् इति आढ्यं भवम् इति। ईषदाढ्यङ्करः, दुराढ्यङ्करः, स्वाढ्यङ्करः इति। तत्र च्वर्थयोः इति किमर्थं? यत्र च्वि अर्थः नास्ति तत्र तु अयं नियमः न भवति। तत्र तु केवलं तत्र खल् प्रत्ययः न भवति, आढ्येन सुभूयते इत्येव तत्र भवति। तत्र तु भूधातोः खल् प्रत्ययः न भवति इत्यर्थः तस्य। एतावत् एतस्य विवरणमस्ति। एतत् सूत्रम् अत्र समाप्यते। कर्तृकर्मणोश्च भूकृञोः, कर्तृकर्मणोः ईषदादिषु च उपपदेषु भूकृञोः खल् स्यात्। यथासंख्यं नैष्यते। कर्तृकर्मणि च धातोः अव्यवधानेन प्रयुज्ये, तत्र अव्यवधानम् आवश्यकं। तत्र ईषदादयस्तु ततः प्राक्। तत्र पश्यतु, अनाढ्येन ईषद् आढ्यं भवम्। यदा तत्र साक्षात् धातोः पूर्वमेव आढ्यम् इति तत्र च्वर्थः, तत्र कर्म तत्र अस्ति, कर्ता वा कर्म वा, तत्र यत्किमपि प्रयोक्तव्यं तत् पूर्वमेव। अत्र कर्तृकर्मणोः इति कर्तृ अस्ति। तदनन्तरं पुनः खित्वाद्मुम्, अनाढ्येन दुःखेन भूयते इति दुराढ्यं भवम्, ईषदाढ्यं भवम्, स्वाढ्यं भवम्, ईषदाढ्यङ्करः, दुराढ्यङ्करः, स्वाढ्यङ्करः च्वर्थयोः किम् इति आढ्येन सुभूयते इति उक्तम्। अग्रिममस्ति आतो युच् इति अस्ति। आतो युच् इति अग्रिमं सूत्रं, द्विपदं सूत्रम्। आतः युच्, खलः अपवातः इति उक्तम्। अर्थात् खल् प्रत्ययस्य अपवाद सूत्रमस्ति एतत् सूत्रम्। पश्यतु, आतः युच् इति द्विपदं सूत्रम्। आतः इति पंचमी एकवचनं, युच् इति प्रथमा एकवचनम् इति अस्ति। पंचमी एकवचनं, तदनन्तरं तत्र युच् इति प्रथमा एकवचनं। युच् इति प्रत्ययविधायकं सूत्रमस्ति। कृच्छ्राकृच्छ्रार्थेषु इति अनुवर्तते। ईष्टदुष्टुषु कृच्छ्राकृच्छ्रार्थेषु इति तत्र अनुवृत्ति भवति। इति अर्थात् ईषदुष्टुषु कृच्छ्राकृच्छ्रार्थेषु खल् इति सूत्रात् ईषदुष्टुषु तदत्र दत्तं नास्ति, परन्तु ईषदुष्टुषु इत्यपि अनुवर्तते। कृच्छ्राकृच्छ्रार्थेषु इत्यपि अनुवर्तते। एवम् अनुवृत्तिः अस्ति। ईषदादयः अनुवर्तन्ते इति उक्तम्। कर्तृकर्मणोः इति विषयः अत्र नास्ति। खलः अपवादः, खलः अपवादः। सूत्रार्थः एवमस्ति। कृच्छ्राकृच्छ्रार्थेषु ईषदादिषु उपपदेषु आकारान्तेभ्यः धातुभ्यः युच् प्रत्ययः भवति इति उक्तम्। किमस्ति?
कृच्छ्राकृच्छ्रार्थेषु ईषदादिषु उपपदेषु कृच्छ्रार्थे अकृच्छ्रार्थे ईषद दुस सु इति उपपदं भवति। तत्र किं भवति आकारान्तेभ्यः धातुभ्यः युज् प्रत्ययः भवति। आकारान्तेभ्यः धातुभ्यः युज् प्रत्ययः भवति। तत्र एवम् अस्ति कृच्छ्राकृच्छ्रार्थेषु ईषदादिषु उपपदेषु आकारान्तेभ्यः धातुभ्यः युज् प्रत्ययः भवति इति उक्तम्। युज् प्रत्यय विधायकं सूत्रम्। तत्र पश्यामः वयम् अत्र पश्यतु कलह अपवादः इति उक्तम्। अत्र पश्यतु कर्तृकर्मणोरिति न अनुवर्तते अस्वरितत्वात् ईषदादिषु कृच्छ्राकृच्छ्रार्थेषु उपपदेषु आदन्तात् धातोः युच् स्यात् इत्यर्थः इति उक्तं। तत्र एवं तस्य विवरणं दत्तम्। ईषदादिषु कृच्छ्राकृच्छ्रार्थेषु उपपदेषु आदन्तात् धातोः युच् स्यात् इति मनोरमा। तयोरेवेति भावे कर्मणि च। तत्र पश्यामः वयम् उदाहरणमस्ति। तत्र ईषत्पानः सोमो भवता इति उदाहरणम्। ईषत्पानः सोमो भवता इत्युक्ते तत्र एवमस्ति किंचित् पानः सोमो भवता सोमः तत्र कर्मणि अथवा भावे प्रयोगः भवति। सोमः इति कर्म तत्र भवता सोमः ईषत्पानः इति अस्ति कृच्छ्रार्थे कष्टार्थे तुस्तपूर्वक ईषत्पानः ईषत्पूर्वक पा धातु तत्र ईषत्पानः इति भवति। प्रक्रियां पश्यामः। ईषत् इति योजनीयं तावदेव। पा धातु अस्ति। अस्माभिः प्रक्रिया तु सरला अस्ति तत्र किमपि नास्ति। यदा ईषत् इति योजयितुं भवन्तः जानन्ति पा धातोः युच् भवति। पा धातोः युच् भवति चेत् तत्र ईषत् पिबति इति दुःखेन पीयते इति दुष्पानः इति भवति। सुखेन पीयते इति सुपानः इति भवति। ईषत् इति उपसर्गः भवति उपपदं भवति चेत् ईषत्पानः इति भवति। आतो युच् युवोरनाकौ इति तत्र किं भवति पा धातोः युच् भवति चेत् योरनाकौ इति तत्र अन पा अनन्तरम् अन इति भवति। यदा भवता द्वारा सोमरसपानं कठिनमस्ति इति अस्ति। तत्र आतो युच् इति खल् युच् अनुबन्धलोपः भवति। तर्हि यु इति भवति अनादेशः दुष्पान इति पान। एतेन सह दु योजयति चेत् सुपान सुयोजयति सुपान भवति। दुस् स्थापयति दुष्पान इति भवति। ईषत् भवति चेत् ईषत्पानः इति। दुष्पानः सोमो भवता अन्यथा एवमेव भवति। तत्र एवं प्रक्रिया अस्ति। इतोपि एकं वार्तिकमपि तत्र अस्ति। यूथि दृशि धृषि मृषिभ्यो युज् वाच्यः इति। यूथि दृशि धृषि मृषिभ्यः तत्र किं युज् वाच्यः इति अस्ति भाषायाम्। अर्थात् सामान्य भाषा लौकिक प्रयोगे शास यूथ दृश्य धृष्य मृष एतेभ्यः धातुभ्यः युज् प्रत्ययः भवति इति उक्तम्। यदा एवमेव उपसर्गः भवति शास यूथ दृश्य धृष्य अनन्तरं मृष। एतानि उदाहरणानि तु प्रसिद्धानि। दुःशासनः दुर्योधनः इत्यादि उदाहरणानि तत्र भवन्ति। एवं दुर्दर्शनः दुर्धर्षणः दुर्मर्शनः इत्यादि उदाहरणानि ततः भवन्ति। एवं दुःखेन शास्यते इति दुःशासनः। तत्र किमस्ति
शास धातु अस्ति। दुर् उपसर्गपूर्वक शास धातु। दुर् उपसर्गपूर्वक शास धातु अनेन वार्तिकेन किं भवति? शास धातु अनेन वार्तिकेन यु भवति। तत्र एवं भवति। रेफस्य विसर्गः भवति तर्हि तत्र दुः इति भवति, शास इति भवति, अन भवति, मिलित्वा दुःशासन इति शब्दः भवति। एवं भवति। तस्मात् सुप्रत्यये विसर्गे दुःशासनः इति भवति। एवमेवं दुःखेन युध्यते इति दुर् युध यु दुर्योधनः इति तत्र भवति। दुःखेन युध्यते, युध धातु, तस्य गुणः भवति दुर् इति भवति, युध इति धातुः, तदनन्तरं यु इत्यस्य स्थाने अन। तत्र यु इत्यस्य उकारस्य गुणः भवति, तर्हि दुर् योध न इति दुर्योधन दुर्योधन इति शब्दः भवति। दुर्योधन इति प्रातिपदिकं भवति, तस्मात् सुप्रत्यये विसर्गे दुर्योधनः इति भवति। एवं दुःशासनः, दुर्योधन इत्यादि इति अस्ति। तत्र अन्यधातवः तत्र सन्ति। दृशधातु अस्ति चेत् दुर्दर्शनः इति रूपं भवति। दृशधातु अस्ति चेत् दुर्दर्शनः, दृशधातु अस्ति चेत् दुर्धर्षणः, मृषधातु अस्ति चेत् दुर्मर्षणः इत्यादि उदाहरणानि तस्य उदाहरणानि भवन्ति। इदानीं तावदेव अस्ति तस्य विवरणं। तदनन्तरं वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति षात् पदान्तात् इति अग्रिमं सूत्रम्। षात् पदान्तात् आनुषङ्गिकं सूत्रम्। आनुषङ्गिकं सूत्रमस्ति। अष्टमाध्यायस्य तत्र मूर्धन्यादेश विषयः तत्र अस्ति, नत्वविधायक विषयः अस्ति। षात् पदान्तात् इति अस्ति। षात् पदान्तात् इति द्विपदं सूत्रम्। षात् पदान्तात् इति तत्र सूत्रम्। षात् अनन्तरं पदान्तात्। षात् इति षकारात्। षकारात् पदान्तात् उत्तरस्य नकारस्य नकारादेशः न भवति इति सूत्रार्थः। नस्य नः नकारस्य नकारादेशः न भवति। तत्र पश्यतु, षकारात् पदान्तात् उत्तरस्य नकारस्य इति अस्ति। पदान्तात् षकारात् उत्तरस्य नकारस्य नकारादेशः न भवति इति तत्र नकारस्य नकारः नकारविधायकं सूत्रं वयं पश्यामः। तत्र किमस्ति इति तत्र कृत्यचः इति सूत्रम् अत्र विषयः अस्ति। कृत्यचः इति एकं सूत्रमस्ति। तेन सूत्रेण तत्र एतद् षत्वं भवति, तस्य पुनः निषेधः क्रियते। एतत् सूत्रमस्ति कृत्यचः इति तत्र सूत्रम्। रेफयुक्तेन उपसर्गेण सह प्रयुज्यमानात् धातोः विहितस्य कृत्प्रत्ययस्य अच्वर्णात् परस्य नकारस्य नत्वं भवति। तत्र एवमस्ति। यदा उदाहरणं पश्यामः, निष्पानम् इति अस्ति अत्र उदाहरणं।
एतत् पश्यतु निष्पानम् इति अस्ति। निष्पानम् इत्यत्र पापाने इति धातु निर उपसर्गः निर पा युच् तर्हि युच्चागमः भवति युच् प्रत्ययः भवति युच् प्रत्ययः भवति चेत् तस्य अनादेशः भवति निरपान इति भवति निरपान निरपान इति भवति। रेफस्य विसर्गः भवति विसर्गस्य सकारः भवति सकारस्य षकारः भवति इति तत्र सन्ति नियमाः। रेफस्य विसर्गः निहिपान तस्य पुनः विसर्जनीयस्य सः इति सकारः निसपान पुनः तस्य षत्वं तर्हि निष्पान निष्पान इति भवति। एवं स्थितिः अस्ति निष्पान इति भवति। तर्हि अत्र तत्र षकारः अस्ति कृत्यचः इति सूत्रेण तत्र नत्वं भवितुम् अर्हति। एतदेव रेफयुक्तेन रेफमासीत् पूर्वं रेफयुक्तेन उपसर्गेण सह प्रयुज्यमानात् धातुः अत्र रेफयुक्तौ उपसर्गः आसीत् निर इति अस्ति। कृत् प्रत्ययस्य अत्र कृत् प्रत्ययः अस्ति युच् अच्वर्णात् परस्य नकारस्य अत्र अच्वर्णात् परस्य अच्वर्णः अस्ति आकारः तस्मात् परस्य नकारस्य नत्वं भवितुम् अर्हति। अत्र अत्र नत्वं भवितुम् अर्हति कृत्यचः इति सूत्रेण तस्य निषेधः क्रियते। अत्र अत्र पश्यतु षात् पदान्ते यदा षकारः भवति तस्मात् परस्य नकारस्य णकारः न भवति। कारणं तत्र अट्कुप्वाङ्णम् इति व्यवहारः भवति चेदपि न भवति चेत् तत्रैव तदस्माभिः ज्ञातव्यं। तर्हि अत्र नकारस्य नकारादेशः न भवति निष्पानम् इत्येव रूपं भवति निष्पानम् इत्येव रूपं भवति। एवं सर्पिष्पानम् इति अपरम् उदाहरणमपि अस्ति। सर्पिष्पानम् इति अस्ति। तत्र षकारात् परः अस्ति चेदेव अयं विषयः अस्ति अन्यथा न भवति। यदा पश्यतु निर्णयः इत्यत्र प्रत्युदाहरणं पश्यतु तत्र षा नास्ति निर अस्ति परन्तु निर इत्यस्य नकार षा न भवति तस्मात् निर्णय निर्णय इत्येव रूपं भवति। कृत्यचः इति निर्णयः इति भवति। निर उपसर्गपूर्वक नी धातोः पुनः निर्णय इति शब्दः भवति। पदान्तात् किम् इत्यपि प्रश्नः। पदस्य अन्ते भवति चेदेव भवति। पुष्णाति इति प्रत्युदाहरणं पुष्णाति इति अस्ति। पुष्णाति इत्यत्र पुष किमस्ति धातुः अस्ति अनन्तरं नाति इति अस्ति प्रत्ययः। अत्र किमस्ति पदान्तत्वं नास्ति। पुष धातोः अस्ति पुष्णाति इति अस्ति पुष्णाति तत्र पदान्तत्वं नास्ति षकारस्य तेन कारणेन तत्र न भवेत् इति तद् प्रत्युदाहरणम्। पदे अन्तः पदान्तः इति सप्तमी समासः अयम् इति विवरणम्। तेन इह सुसर्पिष्केण इति सुसर्पिष्केण इति अर्थात् तत्र विवरणमस्ति पदान्तादित्यस्य कः अर्थः स्वीकरणीयः पदस्य अन्तः इति षष्ठी तत्पुरुषः इति न स्वीकृत्य पदे अन्तः पदे एकं पदं तस्मिन् अन्तः इत्यर्थः सप्तमी तत्पुरुषः स्वीकरणीयः। एवं स्वीकरोति चेत् तत्र पदे परे अन्तत्वम् इति षकारस्य भवति तेन कारणेन नत्वनिषेधः भवति। एतस्य विवरणम् अहं किञ्चित् इतोपि करिष्यामि अग्रिमे वर्गे। वयम् इदानीं किञ्चित् समयः अपेक्षितः तेन कारणेन एतस्य विवरणं यदा अग्रिमवर्गे करिष्यामि। इदानीं वयम् अत्र तिष्ठामः।
एतत् शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति।